देवावन्ति शोभाय पुत्राणमन्तु ओम शान्ति शान्ति प्रथमाय च नमः आसने च गिराय च नमः शीघ्रियाय च शीघ्राय च नमः पूर्ण्याय च वस्त्रण्याय च नमः स्रोतस्याय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परिजाय च नमो मध्यमाय च वटोजने च नमो डिम्बने च कवचने च नमः सुताय च सुमसेनाय च नमो दुर्गाय च हनन्याय च नमो कृष्णये च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निषण्डिने च जुधिमते च नमस्ते च जुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्मृत्याय च पक्षाय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च आद्याय च वैशन्ताय च नमः पूज्याय च वक्ष्याय च नमो वर्ष्याय च भक्ष्याय च नमो मेघ्याय च विद्युत्याय च नित्याय च तप्याय च नमो वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वगाय च दूरे वगाय च नमो हिंत्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमस्तेभ्याय च सूर्याय च नमः पार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आचार्याय च राज्याय च नमः शिष्याय च भेन्याय च नमः सुतथ्याय च प्रभाग्याय च नमः हिरण्याय च प्रवत्साय च नमः किंशिराय दक्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो नरण्याय च निवेश्याय च नमः सौम्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोभ्याय च लभ्याय च नमः पूर्व्याय च शून्याय च नमः पर्ण्याय च पर्णशव्याय च प्रमाणाय च विघ्नते नमः आद्यते च प्रख्यते